ज्योतिर्गमय मृत्योर्मा अमृतंगमय। ओम शांति शांति शांति। मातृदेवो भव पितृदेवो भव आचार्य देवो भव अतिथि देवो भव। ओम सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति। हरिः ओम। धन्यवादः महोदय। नमस्कारं नमस्कारः महोदय। Now I request Akanda Hemakant Prabhakar Rao Mahodaya to carry on with the session. Recording is आरम्भं कृतवती। recording आरम्भः महोदय। अस्तु धन्यवादः। अद्य आरम्भं कुर्मः। इदानीम् अहं शेर् करोमि, पञ्चतन्त्रकथा शेर् करोमि, पठामः। शेरिंग आरम्भं करोतु। शेरिंग ललिता महोदय शेरिंग परमिशन ददातु। आप को-होस्ट बन गया ना अभी। शेरिंग परमिशन आवश्यक। महोदय आपका भी मैं को-होस्ट बना दिया ना, शेयरिंग का ऑप्शन है ना। आगच्छतु వచ్చింది। महोदय नमस्कारः। नमस्कारः। पश्यन्ति खलु सर्वेभ्यः पश्यन्ति खलु। आं महोदय। अस्तु। इतः पूर्वं वयं किं कृतवन्तः? प्रथमं प्रार्थनाश्लोकान् पठितवन्तः पञ्चतन्त्रकथे। तदनन्तरं सर्वे देवतानाम् आराध्य तदनन्तरं कथा आरम्भं कृतवन्तः। कथाविषये किञ्चित् प्रस्तावना ददामि। कथाविषये किम् अभवत्? तत्र पूर्वकथा अस्ति। पञ्चतन्त्रकथा तत् शास्त्रं परम्परा एव श्रूयते। दक्षिणात्ये जनपदे मैलारोप्यं नाम नगरम् अस्ति। सो दक्षिणदेशे भारतवर्षे दक्षिणदेशे जनपद नाम मैलारोप्यम् इति जनपद नाम नगरस्य मैलारोप्यं नाम नगरम् अस्ति। कुत्र? दक्षिणदेशे भारतवर्षे दक्षिणदेशे मैलारोप्यं नाम नगरम् अस्ति। तत्समये अस्ति। तत्र अमरसिक्तिः नाम राजा आसीत्। राज्ञः नाम अमरसिक्तिः। राज्ञः नाम अमरसिक्तिः। सः सर्वेभ्यः याचकेभ्यः कल्पवृक्ष इव ददाति स्म। अर्थात् कल्पवृक्षां किं करोति? कल्पवृक्ष यदा अस्माकम् इच्छाः भवन्ति तान् सम्पूर्णं पूरयति, दारिद्र्यं नाशयति। कल्पवृक्षः दारिद्र्यं नाशयति, सर्वान् कामितान् ददाति खलु। सर्वेभ्यः याचकेभ्यः कल्पवृक्ष इव ददाति स्म। यदा कल्पवृक्षः सर्वेभ्यः कृते सर्वं ददाति, दारिद्र्यं नाशयति, तथैव अमरशक्तिः अपि सर्वेभ्यः इच्छानां सम्पूर्णं करोति इति अर्थः।
श्रेष्ठाः राजानः सर्वदा नमस्कारकरणेन च तं सम्पादयन्ति स्म। अर्थात् तस्य राज्ये बहवः राज्ञः राजानः सन्ति। ते राजानः अपि तं आस्थानमध्ये आगच्छन्ति स्म। बहवः सामन्तराजाः सन्ति इति अर्थः। श्रेष्ठाः राजानः सर्वदा नमस्कारकरणेन तं सम्मानयन्ति स्म। अर्थात् बहवः राजानः तं राजां बहु सम्मानरूपेण प्रदर्शयन्ति स्म। सः सकलकलासु पारङ्गतः। कः सकलकलासु पारङ्गतः? परशक्ते अमरशक्तिः राज्ञः सकलकलासु पारङ्गतः। तस्य बहुशक्ति तस्य त्रयः पुत्राः सन्ति। कति पुत्राः सन्ति? त्रयः पुत्राः सन्ति। तस्य पुत्राः नामानि कानि? बहुशक्तिः, अग्रशक्तिः, अनन्तशक्तिः च इति त्रयः पुत्राः आसन्। ते अत्यन्त मन्दमतयः, अर्थात् मूढबुद्धयः, ज्ञानं शून्यः, मति नास्ति, अति मन्दबुद्धयः, अर्थात् व्यवहारज्ञानं, नीतिज्ञानं किमपि नास्ति इति प्रथमचरणमस्ति। तदनन्तरं द्वितीयचरणे तात्पर्यमस्ति। अथ तदनन्तरं किम् अभवत्? कदाचित् एकवारं राजा किं कृतवान्? राजा अमरशक्तिः स्वस्य मन्दमतीन् पुत्रान् दृष्ट्वा खेदम् अनुभवन् सचिवन् आहूय एवम् अवदत्। यदा राजा तस्य पुत्रान् दृष्ट्वा बहु खेदम् अनुभवति स्म। तदनन्तरं किं कृतवान्? एकदा सः सचिवान् आहूतवान्। सचिवान् आहूय उक्तवान्। किम् उक्तवान्? हे भो सचिवाः, भवन्तः जानन्ति मम पुत्राः, भो सचिवाः, भवन्तः जानन्ति एव यत् एते पुत्राः शास्त्रेषु अनासक्ताः, विवेकरहिताः च इति। सो किम् उक्तवान् सचिवान् किमुक्तवान् राजा? हे सचिवाः, भो सचिवाः, मम पुत्राः शास्त्रेषु आसक्ताः न सन्ति, विवेकरहिताः सन्ति। तत्कारणात् एतान् दृष्ट्वा पश्यतः मम बहु दुःखम् अनुभवामि। एतान् पश्यतः मम महत् राज्यम् अस्ति चेदपि तत् सुखं न ददाति। अर्थात् महाबृहत् राज्यमस्ति, मम राज्यं बहु बृहत् राज्यमस्ति, अहं चक्रवर्ती अस्मि, बृहत् राज्यमस्ति, परन्तु बहु किमपि कष्टं नास्ति, सर्वे सुखेन वसन्ति मम राज्ये, परन्तु मां सुखं न ददाति। किमर्थं? मम पुत्राः मन्दमतयः, विवेकरहितः, शास्त्रेषु अनासक्तः। तत्कारणात् अहं बहु दुःखम् अनुभवामि। बृहत् राज्यमपि मां सम्यक् सुखं न ददाति इति उक्तवान्। तदनन्तरं पठामः। इदानीं कोऽपि पठन्तु, कोऽपि अन्यजनः, या पूर्व शारदा माता भवतः तदनन्तरं पठतु। सरोजिनी माता। अस्तु महोदय। सरोजिनी माता सरोजिनी जी और प्रभा दुर्गा जी। प्रथम नाम प्रथम दुर्गा, प्रभा दुर्गा अस्ति, तदनन्तरं सरोजिनी अस्ति। कोऽपि प्रथम नाम प्रभा दुर्गा अस्ति अत्र। मम वर्धनम्मा अस्ति, वर्धनम्मा। के शारदा प्रथम नाम अस्ति, द्वितीय नाम वर्धनम्मा जी।
पठितुमिच्छति वा? आम् आम् महोदय। पठतु। विवेकरहिताश्च पठतु अथवा मूलम् अथवा अथवा साध्विदम् उच्यते अजातमृत मूर्खेभ्यः माता मृताजातौ सुतौ वरं यतस्तौ स्वल्प दुःखाय यावज्जीवं जडो दहेत् किन्तया क्रियते धेन्वाया न सूते न दुग्धा कोर्धः पुत्रेण जातेन यो न विद्वान्न भक्तिमान् गुणिगणनारस्मै न पतति कठिने ससंभमा किं ससंभ्रमा यस्य तेन अम्ब यदि सुतिने वद वन्ध्या कीदृशी भवति। अत्र भवती स्थापयतु। तदनन्तरं अन्नपूर्णा सिस्टर् अन्नपूर्णाजी पठतु पदच्छेदः पठतु भवती। अन्नपूर्णा शिष्टा नमस्कारः महोदय। पदच्छेदः अथवा साधु इदम् उच्यते अजात मृत मूर्खेभ्यः मृता जातौ सुतौ वरं यतः तौ स्वल्प दुःखाय यावज्जीवं जडः दहेत् किन्तया क्रियते धेन्वा यानसूतेन दुग्धदा कः अर्थः? दुग्धदा नास्ति दुग्धा ఇక్కడ అట్లానే ఉంది గీత టైపింగ్ మిస్టేక్ दुग्धा कः अर्थः? दुग्धदा आफ् वक्तुम् आवश्यकं दुग्धा। कः अर्थः पुत्रेण जातेन यः न विद्वान् न भक्तिमान् गणनारम्भे न पतति कठिनी ससंभ्रमा यस्य तेन अम्बा यदि सुतिनौ वद वन्ध्या कीदृशी भवति। तदनन्तरं तात्पर्यं पठामः। तदनन्तरं कः अस्ति? सरोजिनी। नमस्ते महोदय। अहं सरोजिनी। अथवा इदं यदृच्छेत् तत् साधु एव अजातः मृतः मूर्खः इत्येतेषु विविधेषु पुत्रेषु अजातः मृतः इत्येतौ पुत्रौ एव वरं न तु मूर्खः यतः अजातस्य मृतस्य पुत्रस्य विषये किञ्चित् कालं यावत् स्वल्पं दुःखं भवति परन्तु मूर्खपुत्रस्य यावज्जीवमपि दुःखं जनयति। अस्तु, अवगतमस्ति खलु? अवगतमस्ति?
अवगतमस्ति महोदय। वक्तुं शक्नोति वा स्वभाषया? अथवा इदं यत् उच्यते यदुच्यते यत् उच्यते तत् साधुः एव। यदवा अथवा इदम् उच्यते एतत् प्रकारेण वदन्ति साधु एव। किं साधु अस्ति? अजातः, मृतः, मूर्खः, त्रय प्रकाराः पुत्राः सन्ति। अजातः पुत्रः एव, अर्थात् पुत्रः न अभवत्, जननमेव न अभवत्। अजातः जननम् अभवत् परन्तु मृतः। तृतीय चरणमस्ति मूर्खः। पुत्रः न मृतः परन्तु मूर्खः। त्रयप्रकाराः पुत्राः सन्ति। अजातः स्थितिः सन्ति, त्रयप्रकाराः स्थितिः। अजातः कोऽपि पुत्राः एव न सन्ति। अन्यजनाः पुत्राः आसन्, जन्म अभवत् परन्तु मृताः अभवन्। तदनन्तरं केचन जनस्य सन्तानम् आसीत् परन्तु ते पुत्राः मूर्खाः सन्ति। त्रीणि विषयाणि इत्येषु सप्तमी विभक्ति बहुवचनम्। इत्येषु त्रिविधेषु पुत्रेषु, इत्येषु त्रिविधेषु पुत्रेषु अजातः अर्थात् जननं न अभवत्, मृतः जननम् अभवत् परन्तु मृतवन्तः, इत्येतौ पुत्रौ एव वरं न तु मूर्खः। अर्थात् मूर्खपुत्रेण किमपि सन्तोषं न जनयति। यदा अजातः अस्ति चेदपि किञ्चित् कालं, यतः अजातस्य मृतस्य इदानीं वदतु भवती किं भवती वदतु पुनः। यतः अजातस्य मृतस्य वा पुत्रस्य विषये किञ्चित् कालं यावत् स्वल्पं दुःखं भवति। कञ्चित् कालं कालं पुल्लिङ्ग शब्दं, कालः कालं, कञ्चित् कालं। कञ्चित् कालं, कः कालः? कञ्चित् कालः, कञ्चित् कालः, कञ्चित् कालं यावत् అంటే కొంతకాలం అనండి. కొంతకాలం, स्वल्पसमयमेव दुःखम् अनुभवामः। यथा अजातस्य पुत्रः न सन्ति, स्वल्पकालं दुःखम् अनुभवामः। मृतः सन्ति, स्वल्पकालं दुःखम् अनुभवामः। यतः अजातस्य मृतस्य वा पुत्रस्य विषये, अजातस्य विषये पुत्रस्य मृतस्य पुत्रस्य विषये कञ्चित् कालम् अर्थात् स्वल्पकालं यावत् स्वल्पं दुःखं भवति। यावत् दुःखं भवति, यदा दुःखं भविष्यति स्वल्पकालमेव दुःखं भविष्यति, परन्तु मूर्खपुत्रस्य दुःखं जानाति। मूर्खबद्धस्य कालं कं भवति? यावज्जीवम् अपि। यदा जीवनं भवन्ति यावज्जीवमपि दुःखं जनयति। स्वल्पकालं नास्ति, यावज्जीवनं दुःखं जनयति, यावद्देवं दुःखम् अनुभवामः इति अत्यन्त कष्टकारणमस्ति खलु। यदा स्वल्पकालमेव दुःखमस्ति चेत् दुःखम् अनुभवामः, तदनन्तरं विस्मरामः। जीवनं कदापि चलति, परन्तु यदा पुरतः मूर्खपुत्राः सन्ति, अग्नाः सन्ति, तां दृष्ट्वा वयम् अति दुःखम् अनुभवामः खलु। जीवितान्तं दुःखम् दुःखम् अनुभवामः इति अत्र अर्थः। तदनन्तरम् अन्य कोऽपि पठतु। प्रभादुर्गा पठति वा? प्रभादुर्गा।
हाँ अवगतमस्ति वक्तुं शक्नोति वा स्वभाषायां न सन्ति न शक्नोति अस्तु या धेनुः न सूते अर्थात् शिशुं न ददाति शिशुः न सन्तानं नास्ति तस्य सन्तानं सन्तानं न भवति तस्य यस्य धेनोः सन्तानः नास्ति दुग्धं च न ददाति सन्तानः अस्ति चेत् दुग्धं न ददाति तया किं वा प्रयोजनं नास्ति खलु सन्तानं नास्ति दुग्धमपि न दातुं शक्नोति कः क्रियाणां करोति यः विद्वान् नास्ति तथैव विनयशीलश्च नास्ति तेन जातेनापि पुत्रेण किं प्रयोजनं यदा विना दुग्धं धेनोः प्रयोजनं नास्ति तथा विनयशीलरहितः नास्ति विनयशीलश्च अर्थात् विनयशीलरहितः विनयशीलता नास्ति विनयशीलरहितः तावत् पुत्रेण किं प्रयोजनं के जातेनापि ते पुत्रः सन्ति परन्तु प्रयोजनं किमस्ति प्रयोजनं किमपि नास्ति खलु इति यदा गावः प्रयोजनं नास्ति धेनोः प्रयोजनं नास्ति विना दुग्धं तदा मूर्खपुत्रस्यापि प्रयोजनं किमपि नास्ति इति अर्थः अनन्तलक्ष्मी महोदय सद्गुणवतां गणानां गणना यदा आरभ्यते तदा यस्य नामोल्लेखनाय कठिनी लेखनाय उपयुज्यमानः साधनविशेषः सत्वरं न प्रवर्तते तस्य मातापि यदि पुत्रवती इति कथ्यते तर्हि वन्ध्या इति पुनः कां निर्देशुं शक्नुयाम गुणीपुत्रः एव वस्तुतः पुत्रः तादृशस्य पुत्रस्य अभावे नारी वन्ध्या इत्येव चिन्तनीयम् इति भावः वक्तुं शक्नोति वा सद्गुणवतां गणानां गणना अर्थं न अभवत् महोदय गुणीपुत्रः एव वस्तुतः पुत्रः गुणी नास्ति चेत् तत् माता अपि वन्ध्या इति भावः अस्ति सो सद्गुणवतां गणानां गणना अर्थं पश्यामः अत्र किं लिखितवन्तः विष्णुशर्मणा किं लिखितम् इति पश्यामः सद्गुणवतां गणानां षष्ठीविभक्ति बहुवचनं यदा वयं सद्गुणवन्तस्य पुत्रस्य गणना आरम्भं कुर्मः सद्गुणवतां गणानां गणना यदा आरभ्यते यदा वयं सद्गुणानां गणना सद्गुणवतां गणानां गणना सद्गुणवतां गणानां गणना लिखितुम् आरम्भं कुर्मः नाम उल्लेखनया अर्थात् नामानि लिखितुम् आरम्भं कुर्मः एका माता आगतवती परन्तु तस्य पुत्रस्य नाम न वदति किमर्थम्
सः मूर्खः कारणात् सो लेखनाय उपयुज्यमान साधनविशेषु सत्वरः न प्रवर्तते तस्य मातापि यदा पुत्रवती इति कथ्यते तत्र यथा न पुत्रवती न सत्वरः न प्रवर्तते पुत्रः नास्ति इति वर्तते अर्थात् किम् उक्तवती अहं वञ्जा समानः इति उक्तवती कथ्यते तर्हि वञ्जा इति पुनः किं निर्देशं शक्नुयामः अर्थात् सा पुत्रवती इति वक्तुमपि न शक्नोति सः मम पुत्र लज्जापूर्णा भवति लज्जा यदा तस्य पुत्रः अग्नः मूढः तत्कारणात् मम पुत्रः एव नास्ति इति चिन्तयति अस्ति चेदपि किमपि प्रयोजनं नास्ति खलु सदा चिन्तनमेव सो तत्कारणात् सा उक्तवती मम पुत्रः एव नास्ति सत्वरं न प्रवर्तते तस्य मातापि यदि पुत्रवती अति परन्तु तथैव वदति तथैव कथ्यते तर्हि वञ्जा इति पुनः कां निर्देशनं शक्नुयामः सो वञ्जा वदामः वा पुत्रवती वदामः वा वञ्जा एव वरम् गुणीपुत्रः एव वस्तुतः पुत्रः तादृशस्य पुत्रस्य अभावे अर्थात् किम्? नास्ति चेदपि पुत्रस्य अभावे अर्थात् पुत्रः पुत्राः एव न सन्ति इति अभावे मस्त् न भवितुम् अभावे अर्थात् न भवितुम् पुत्रस्य न भवितुं नारी वञ्जा इत्येव चिन्तनीयम् इति भावः तादृशस्य पुत्रस्य के पुत्रस्य अभावे तादृशस्य पुत्रस्य अभावे नारी वञ्जा इत्येव चिन्तनीयम् इति भावः पुत्रवती एव परन्तु वञ्जा समानम् इति अर्थः सुरेश बाबू महोदय पठितुं शक्नोति विशेषः अत्र विशेषं किमस्ति विशेषविशेषं सुतः अस्याः अस्ति इति सुतिनी शब्दस्य अर्थं दत्तवन्तः सुतिनी अर्थात् किमस्ति अस्याः अस्ति इति सुतिनी सा महिला पुत्र संतानवती सा सुतिनी या महिला संतानवती सा सुतिनी या महिला संतानवती सा सुतिनी अस्तु नेक्स्ट सुरेश बाबू महोदय मूलं पठतु तदनन्तरं महोदय तदेतेषां यथा बुद्धिप्रकाशो भवति तथा कोऽप्युपायो नुष्टियताम् अत्र च मद्दत्तां वृत्तिं भुञ्जानानां पंडितानां पंचशती तिष्ठति तत्ते याय मम मनोरथाः तत्तो येय मम मनोरथाः सिद्धिं यान्ति तदानुष्ठीयताम् इति तदेतेषां यदा बुद्धिप्रकाशो भवति तदेतेषां पदच्छेदः अस्ति अत्र
परन्तु अहं पठामि पुनः एकवारं। तदेतेषां यथा बुद्धिप्रकाशे भवति तथा कोऽप्यनुप्यो अनुष्ठीयताम्। अत्र च मद्दत्तां वृत्तिं भुञ्जानानां पंडितानां पंचशती तिष्ठति। तत्तु यया मम मनोरथाः सिद्धिं यान्ति तदानुष्ठीयताम् इति। अस्तु, अग्रे पठतु महोदय, सुरेश महोदय अपि अग्रे पठतु। तत् एतेषां यथा बुद्धिप्रकाशः भवति तदा कः अपि उपायः अनुष्ठीयताम्। अत्र च मद्दत्तां वृत्तिं मुञ्जानानां पंडितानां पंचशती तिष्ठति। ततः यया मम मनोरथाः किञ्चित् दोषमस्ति, मुञ्जानां नास्ति भुञ्जानां, मकारं टैपिङ्ग् मिस्टेक् अस्ति। भकारम् अभी आगामी दिने अहं परिष्कृत्वा पुनः प्रेषयामि। ये मकारं नास्ति भकारमस्ति। भुञ्जानानां पंडितानां पंचशती तिष्ठति। ततः यया मम मनोरथाः सिद्धिं यान्ति तदा अनुष्ठीयताम् इति। अवगतमस्ति? किमपि किञ्चित् अवगतम् अभवत्? किमपि अवगतम् अभवत्? न अभवत्? न महोदय, अस्तु, अग्रे अनुष्ठीयताम् अर्थम् अनुष्ठीयताम् अर्थात् नेर्पिच पाठयतु। अनुष्ठानं करोतु। अनुष्ठानं पाठयतु। गौतम जी तात्पर्यं पठतु। गौतम न इच्छन्ति वा? अहं पठामि महोदय। पठतु। कः? शारदा। पठतु। तात्पर्यं तस्मात् भवन्तः कमपि उपायं कुर्वन्तु येन एतेषां बुद्धिविकासः भवेत्। अत्र मदीये आस्थाने तादृशाः 50 पंडिताः सन्ति ये मया दत्तां वृत्तिं उपभुञ्जानाः सन्ति। भवन्तः उपभुञ्जमानाः ఇక్కడ రాంగ్ ఉంది సార్, బుక్ లోపల భుంజామానాం भुञ्जमानाः सन्ति। भवन्तः सर्वे मम अपेक्षा यया पूर्णा भवेत् तथा कुर्वन्तु इति। अर्थं वक्तुं शक्नोति खलु? आम् महोदय, स्वल्पम् अर्थं करोमि। वदतु, स्वभाषया वदतु। मम आस्थाने 500 पंडितानां सन्ति। मम दत्तं वेतनं उपयोगं कुर्वन्ति। कमपि उपायं वदतु। तत् कारणेन मम पुत्राः विकासाः भवन्ति। अहं वदामि, पुनः एकवारं पदच्छेदं पठामः। तत् एतेषां, तदेतेषाम् अर्थात् तत् एतेषां, तथैव अवगाहनं कर्तुम् आवश्यकं। विभाजनं कृत्वा, पदविभाजनं कृत्वा अवगाहनं कर्तुम् आवश्यकं। तदेतेषाम् अर्थात् तत् एतेषां। यथा बुद्धिप्रकाशो नास्ति, बुद्धिप्रकाशः, अत्र संधि अस्ति। सो बुद्धिप्रकाशः भवति तथा को अपि उपायो निष्ठीयताम् अर्थात कः प्लस अपि, कोपि, कः प्लस अपि
कोऽपि कोऽप्यु को अपि प्लस उपायः अप्युपायः अप्युपायो उपायः अत्र विसर्गः अस्ति अत्रापि विसर्गः अस्ति अकारमस्ति को अपि उपायः अनुष्ठीयताम् उपायः प्लस अनुष्ठीयताम् कः प्लस अपि कोऽपि अपि प्लस उपाय अप्युपाय उपायः प्लस अनुष्ठीयताम् उपायोनिष्ठिता अनुष्ठीयताम् उपायोनिष्ठीयताम् तो अर्थात कति पदानि सन्ति अत्र कः एकः अस्ति एकपदमस्ति अपि एकपदमस्ति उपाय एकपदमस्ति अनुष्ठीयताम् एकपदमस्ति चत्वारि पदानि सन्ति अत्र कः अपि किम् अभवत् कोऽपि अभवत् कोऽपि प्लस उपायः कोऽप्युपायः अभवत् कोऽप्युपायः प्लस अनुष्ठीयताम् कोऽप्यपाय उपायानुष्ठिताम् इति अभवत् सो अर्थः किमस्ति तत् एतेषां यथा बुद्धिप्रकाशः भवति एतेषां पुत्राणां बुद्धिविकासनं कर्तुं कः अपि कोऽपि जनः कः अपि पण्डितः कः अपि सचिवः कः अपि सचिवानां मध्ये कोऽपि उपायम् अनुष्ठीयताम् उपायं सूचयताम् उपायं दद्यताम् दीयताम् उपायं दीयताम् इति सः अभ्यर्थितवान् केन अभ्यर्थितवान् केषाम् केभ्यः कैः अभ्यर्थितवान् सचिवैः पंडितैः सचिवैः पंडितैः सचिवैः अभ्यर्थितवान् सचिवानाम् आहूतवान् खलु सो सचिवैः अभ्यर्थितवान् यदा मम पुत्रस्य बुद्धिविकासः पुत्राणां बुद्धिविकासः के कर्तुं शक्नोति कथं कर्तुं शक्नुमः इति विषये किञ्चित् प्रकाशनं करोतु किञ्चित् मार्गदर्शनं करोतु किञ्चित् वदतु इति राजा सचिवानाम् अभ्यर्थितवान् खलु अत्र च मद् दत्त अत्र अर्थात् मम आस्थाने अत्र अर्थात् किमस्ति मम आस्थाने मम राज्ये मद् दत्ताम् अर्थात् मत् दत्ताम् मत् शब्दम् अहं शब्दस्य पंचमी विभक्ति मत् दत्ताम् मम तः कोऽपि धनं स्वीकृतवन्ति वृत्तिः अर्थात् वेतनं वृत्तिः अर्थात् सैलरी वृत्तिम् अर्थात् सैलरी धनं वेतनं स्वीकुर्वन्ति कति भुञ्जमानानां वेतनं स्वीकृत्य भुञ्जमानानां भोजनं कुर्वन्ति अर्थात् वेतनं स्वीकृत्य तस्य जीवनं कुर्वन्ति भुञ्जानानाम् अर्थात् जीवनं कुर्वन्ति ममतः वेतनं स्वीकृत्य जीवनं कुर्वन्ति तेषां पंडितानां कति सन्ति 500 महोदय 500 पंडितानां अर्थात् 500 500 पंडितानि सन्ति तत्र इति तिष्ठन्ति ततः 500 पंडिताः सन्ति तिष्ठन्ति अर्थात् मम आस्थाने सन्ति इति अर्थं ततः अर्थात् तेषां मध्ये यया मम मनोरथं किमस्ति मम पुत्रस्य विषये विद्यादानं कर्तुं पुत्रस्य विषये बुद्धिप्रकाशं कर्तुम् इति मम मनोरथमस्ति मम मनोरथं किमस्ति बुद्धिप्रकाशं कर्तुं मम पुत्रस्य बुद्धिविकासं कर्तुम् इति मम मनोरथः अस्ति खलु सो मम मनोरथां सिद्धिं यान्ति यदा सिद्धिः भवति यदा मम मनोरथं सिद्धिः भवति तथा अनुष्ठीयतां तथा अनुष्ठानं कुर्यतां तथा आचरण कुर्यतां तथा सूचना दीयताम् इति
अवगतमस्ति खलु सर्वेभ्यः? आं महोदय आं महोदय। अवगतम्। एकस्मिन् समये पण्डितानां पञ्चशती उपयुज्य 500 पण्डिताः, 500 इस् द्विगुसमासं नो सर? पञ्चशती द्विगुसमासमस्ति। पञ्चशती पञ्चानां शतानां समाहारः। पञ्चानां शतानां समाहारः पञ्चशती इति द्विगुसमासमस्ति। अस्तु, उत्तमं। तदनन्तरं पण्डिताः मीन्स् जस्ट् नम्बर्, नाट् पण्डितानां षष्ठीविभक्ति बहुवचनमस्ति। पंडितानां षष्ठीविभक्ति बहुवचनं, भुञ्जानानां षष्ठीविभक्ति बहुवचनं। पंडितानां शब्दस्य विशेषणमस्ति। Sir, why I'm asking is previous in the bold letters it is given panchashati tishtati. There dvigusamasam. Here panchashatam panditanam only sankhya is like we had to take. अवगतं नास्ति उक्तवती। No, sir. In the bold letters padache before padachhedah sentence panditanam panchashati tishtati sentence, isn't it? पंडितानां पंचशती तिष्ठति। There is you have to take dvigu. Now here tatparye panchashatam panditaha means just number, it's not dvigu samasam there. अत्र विवरणम् अत्र कुत्र तात्पर्ये किं लिखितवन्तः? पञ्चशतं पण्डिताः, Only number. इत्र द्विगुसमासं नास्ति। Only number. इति अपि द्विगुसमासमेव, परन्तु इति अव्ययीभावसमासं भवति। यदा द्वे पदा भवति, द्वे पदे भवति, तत्र समासं भवति। समासं वा या सन्धि वा भवेत्। आम् महोदय। सो 500 मिलित्वा लिखितवन्तः, अर्थात् सन्धि या समासः भवेत्। आम् महोदय। सो 500 इति नाम अत्र पञ्च अव्ययमस्ति। ओके। शतं लिखितवन्तः, 500 अत्र इति अव्ययीभावसमासः इति अहं चिन्तयामि। अव्ययीभावः सर? पूर्वपदप्रधानम्। ओके। पूर्वपदप्रधानम् अस्ति वा? 500 500 पण्डिताः। अर्थ अत्र 500 पण्डिताः, 500 पण्डिताः, पञ्चशती तिष्ठति, 500 तिष्ठति इति द्विगुसमासमेव। 500 अत्र विडिविडि पदम् इति लिखितुं शक्नुमः। ओके सर। इट्स् नाट् समस्तपदं। 500। ओके, अस्तु महोदय। 500 पण्डिताः, 500 पण्डिताः, 500 पण्डिताः, 500 पण्डितं। 100 अर्थात् अत्र बहुवचन रूपं भवति। 100 शब्दस्य 100 एकवचनमेव। 500 इति द्विगुसमासमेव, परन्तु नामवाचकरूपेण लिखितवन्तः। अस्तु सर, नपुंसकरूपेण लिखितवन्तः। ओके। अत्र स्त्रीलिङ्गरूपेण लिखितवन्तः, अत्र नपुंसकरूपेण लिखितवन्तः। मगर एक वन समासम can it be in both नपुंसकलिंग and स्त्रीलिंग? पंचशती स्त्रीलिंग, no? 500 स्त्रीलिङ्गरूपं, both लिंग सेम समासम? समासं द्विगुसमासमेव। ओके। यदा अकारं लिखामः नपुंसकलिंग भवति, यदा ईकारं लिखामः स्त्रीलिङ्गं भवति। द्विगुसमासस्य द्वे भवति। पंडिताः सन्ति ये मया दत्तां वृत्तिं सन्ति, मया दत्तं वृत्तिं वेतनम् उपभुञ्जमानाः सन्ति। अत्र 500 पंडिताः मम आस्थाने मम मत् वेतनं स्वीकुर्वन्ति।
भवन्तः सर्वे मम अपेक्षा यथा पूर्णा भवेत्। मम अपेक्षा किमस्ति? बुद्धिविकासः। मम पुत्रस्य बुद्धिविकासः भवेत्, तदपेक्षा पूर्णं भवतु इति कार्यं कुर्वन्तु इति सूचितवान्। तदनन्तरं कापट्टि पद्मावती मातः डॉक्टर पद्मावती। सर तत्र एकः प्रोवाच देव द्वाद शभि द्वादश वर्षाकरणं वर्षैर्व्याकरणं रेफमस्ति खलु अत्र। यस सर। रेफं शै मिलित्वा वक्तुम् आवश्यकम्। द्वादशभिवर्षैर्व्याकरणं सूयते। ततो धर्मशास्त्राणि मन्वादीनि अर्थशास्त्राणि चाणक्य आदीनि कामशास्त्राणि वात्सायनादीनि एवं च वात्सायनादीनि स्थापय तत्र वात्सायनादीनि। तदनन्तरं full stop, I mean stop is there. एवं च ततो धर्मार्थ काम मोक्ष कामशास्त्राणि न्यायन्ते ततः प्रतिबोधनं भवति। तत्रैकः प्रोवाच एव द्वादशाभिवर्षैर्व्याकरणं श्रूयते। ततो धर्मशास्त्राणि मन्वादीनि अर्थशास्त्राणि चाणक्यादीनि कामसूत्राणि चाणक्यादीनि अर्थशास्त्रं। चाणक्य किं लिखितवान्? अर्थशास्त्रं लिखितवान् खलु। तो चाणक्यादीनि अर्थशास्त्राणि मिलित्वा वक्तुम् आवश्यकम्। अर्थशास्त्राणि चाणक्यादीनि कामशास्त्राणि वात्सायनादीनि कामशास्त्राणि चाणक्यादीनि अर्थशास्त्राणि लिखितवान्। धर्मशास्त्राणि मनु लिखितवान्। धर्मशास्त्राणि मन्वादीनि अर्थशास्त्राणि चाणक्यादीनि कामशास्त्राणि वात्सायनादीनि पठितुम् आवश्यकम्। तदा 12 वर्षेभ्यः व्याकरणपठनानन्तरं 12 वर्षाभिवर्षैः व्याकरणं श्रूयते। 12 वर्षं व्याकरणं पठितुम् आवश्यकम्। तदनन्तरं धर्मशास्त्राणि यदा यत् मन्वा लिखितं धर्मशास्त्राणि चाणक्येन लिखितं, अर्थशास्त्राणि वात्सायनेन लिखितं, कामशास्त्राणि पठितुम् आवश्यकं 12 वर्षानन्तरम्। एवञ्च तदनन्तरं धर्मार्थकामशास्त्राणि ज्ञायन्ते। तदनन्तरमेव ज्ञानिः भवन्ति, ज्ञायन्ते। ततः प्रतिबोधनं भवति इति बोधनं तथैव भवति। प्रथमं व्याकरणं 12 वर्षं पठितुम् आवश्यकम् इति केचन वदन्ति इति उक्तवान्। 12 वर्षं कोऽपि बालकः वेदपठनतः आरभ्य सैमिल्टेनियस्लि तथा वेदं व्याकरणमपि मिलित्वा पठति 12 वर्षं। तत्समये वेदं समापनं भवति। तत्समये व्याकरणं वेदं जानन्ति। तदनन्तरं धर्मशास्त्राणि मन्वादीनि अर्थशास्त्राणि एतानि शास्त्राणि पठन्ति। शास्त्रविषयं तदनन्तरं। सो इति वयं यदि न जानीमः बुद्धिमान् न भवेयुः। एवञ्च ततः
धर्मार्थकामशास्त्राणि ज्ञायन्ते इति आवश्यकं। व्यवहारविषये किम् आवश्यकं, जीवनविषये किम् आवश्यकं, धर्म अर्थकामशास्त्राणि विषये आवश्यकं। धर्मार्थकाममोक्षाणि खलु, धर्मार्थकामं जीवनमस्ति, मोक्षं जीवनानन्तरं। सो धर्मार्थकामविषये शास्त्राणि आवश्यकं। धर्मशास्त्रं, कामशास्त्रं, अर्थशास्त्रं, कामशास्त्रं त्रीणि आवश्यकम् अस्माकं कृते ज्ञायन्ते। ततः प्रतिबोधनं भवति। कोऽपि अन्यः पठतु। लक्ष्मी, पद्मजा पठतु। पद्मजा, पदच्छेदः। अस्तु महोदय। हाँ। तत्र एकः प्रोवाच, देव द्वादशभिः। तत्र पुनः वदतु। तत्र वदतु। तत्र एकः प्रोवाच। हिंदी तत्र, न न संस्कृतं महोदय, तत्र। एवमेव उक्तवती। तत्र एकः प्रोवाच, देव द्वादशभिः वर्षैः व्याकरणं श्रूयते, ततः धर्मशास्त्राणि, मन्वादीनि, अर्थशास्त्राणि, चाणक्यादीनि, कामशास्त्राणि, वात्सायनादीनि। एवं च ततः धर्मार्थकामशास्त्राणि जायन्ते, ततः प्रतिबोधनं भवति। स्वीयवाक्येन वदतु। स्वीयवाक्येन पुनः वदतु भवती। स्वीयवाक्यानां वा महोदय? तत्र सर्वान् प्रति राजा पृच्छति किल, ततः अथ ते तस्मिन् एकः उक्तवान् एवं, महोदय राजन्, 12 वर्षैः व्याकरणस्य श्रवणं भवति, तदनन्तरं श्रूयते अर्थात् 12 वर्षैः व्याकरणं पठनम् आवश्यकम् इति श्रूयते। अस्तु महोदय। ओ एवं, श्रूयते नास्ति, व्याकरणस्य पठनम् इति श्रूयते। अस्तु महोदय, क्षम्यताम्। ततः धर्मशास्त्राणि, मन्वादीनि, तदनन्तरं धर्मशास्त्राणि, मन्वादीनि इत्युक्ते धर्मशास्त्राणि मनु आदीनि लिखितं सन्ति वा? लिखितानि। मन्वादीनि अर्थात् मनु, पराशरः, बहवः ऋषयः लिखितवन्तः खलु धर्मशास्त्राणि। एकधर्मशास्त्रं नास्ति, बहवः धर्मशास्त्राः सन्ति। मन्वादीनि, अर्थशास्त्राणि, चाणक्यादीनि, चाणक्यादयः लिखितम् अर्थशास्त्राण्यपि पठनं भवति। तदनन्तरं कामशास्त्राणि, वात्सायनादीनि तेन लिखितम्। एवं च ततः धर्मार्थकामशास्त्राणि ज्ञायन्ते। तेन लिखितं नास्ति, तैः लिखितं। वात्सायनादीनि बहुवचनं खलु। ओ, तैः, क्षम्यतां। वात्सायन एकमेव नास्ति, वात्सायन कामशास्त्रं लिखितवान्, तदनुगुण्य बहवः जनाः कामशास्त्राणि लिखितवन्तः। अस्तु, अर्थात् तैः लिखितम्। अस्तु महोदय, क्षम्यताम्। चाणक्यः अर्थशास्त्रं लिखितवान्, तदनुगुण्य बहवः लिखितवन्तः। सो तैः, तत्रापि तैः एव। आं महोदय, तैः लिखितं सन्ति। एवं च ततः धर्मार्थकामशास्त्राणि ज्ञायन्ते। एवम् एतद्विधम् एते शास्त्राणि सर्वाणि ते ज्ञातुं शक्नुवन्ति। प्रतिबोधनं भवति, अर्थात् अध्ययनं कर्तुम् आवश्यकम् इति। आं महोदय, ततः प्रतिबोधनं भवति। विवेकोदयं भवति। प्रतिबोधनम् अर्थात् विवेकोदयम् अर्थं दत्तवन्तः खलु, ततः विवेकोदयं भवति। प्रतिबोधनं भवति अर्थात् विवेकोदयं। ज्ञानं भवति इति। ज्ञानं भवति, भवति सम्यक् करेक्ट् इति। एकवारं पठतु महोदय, भवती लक्ष्मी महोदय पठतु।
लक्ष्मी अस्तु महोदय, धन्यवादः। लक्ष्मी महोदये, अत्र लक्ष्मी महोदय अस्ति। लक्ष्मी LAKSHM लक्ष्मी महोदय। अहं पठामि वा महोदय? किमपि न शक्नोति। अहं न पठामि इच्छति वा वा? महोदय? हा? वर्धनम् अहं पठामि वा महोदय? न एकवारं पठतु, अन्यः अपि अवकाशं ददामः महोदय। अस्तु अस्तु विद्या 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 कः? विद्या NADLG विद्या नाडिग् महोदय। नडिगुडि नडिगुडि विद्या नडिगुडि। तात्पर्यं पठतु महोदय। अस्तु महोदय। हा। तेषु कश्चित् अवदत्, राजन् 12 वर्षैः व्याकरणं पठितुं शक्यते इति श्रूयते। ततः मनुस्मृत्यादीनि धर्मशास्त्राणि पठितुं शक्यते। तदनन्तरं वात्स्यायनादीनि कामशास्त्राणि पठितुं शक्यन्ते। एवं क्रियते चेत् धर्मार्थकामशास्त्राणि ज्ञातानि भवन्ति। ततः विवेकोदयं भवति इति। इदानीं CU-वाक्यानि वदतु। पुनः किञ्चित् परिवर्तनं कृत्वा वदतु। राजा पृच्छति, ते पण्डितानां प्रति पृच्छति। तेषु एकः वदति, राजन् 12 वर्षपर्यन्तं व्याकरणशास्त्रं पठितव्यं। तदनन्तरं मनुस्मृति आदि धर्मशास्त्रग्रन्थानि पठितुम् आवश्यकं भवति। ग्रन्थाः शब्दं पुल्लिङ्गे शब्दं ग्रन्थाः। ग्रन्थाः पठितुम् आवश्यकं भवति। तदनन्तरं वात्स्यायन आदि लिखितानि कामशास्त्राणि पठनीयं। तदनन्तरं आदि कविनां लिखितानि कामशास्त्राणि पठितुम् आवश्यकं। तदनन्तरं धर्मशास्त्राणां ज्ञानं भवति। ततः प्राप्तुम् आवश्यकं। ततः विवेकोदयः भवति इति। ततः एव विवेकोदयः भवति, विवेकोदयं भवति। सो इति पठितुम् आवश्यकं, विवेकोदयम् आवश्यकं चेत्, विवेकम् आवश्यकं चेत् तदेव न आगच्छति इति वदति सः सचिवः। सो कति वर्षाः पठितुम् आवश्यकं? बहवः वर्षाः पठितुम् आवश्यकं खलु? वर्षं नपुंसकशब्दं। बहवः वर्षाणि पठितुम् आवश्यकं खलु? महोदय। बहूनि वर्षाणि, बहवः नास्ति, बहूनि वर्षाणि पठितुम् आवश्यकं खलु? बहूनि वर्षाणि पठितुम् आवश्यकम् इति ज्ञायते। तदनन्तरं मूलं तदनन्तरं कः पठेत्? लक्ष्मीमहोदय किञ्चित् पठितुम् इच्छति वा? आगच्छतु, अग्रे आगच्छतु, अवकाशं मा त्यजतु। श्रीधर पिप्परि, श्रीधर पिप्परि, पिप्पारि और पिप्परि? श्रीधर महोदय क्षम्यतां। पंकज पूर्वं पंकज अस्ति, पंकज मीना। पंकज मीना पठतु मूलम्। आम्। पठतु महोदय। अत्र अथा पश्यति खलु? हरि ओम्। Pankaj is on mute, sir. पंकज महोदय, पंकज मीना, श्रीधर पिप्पारि, समयं व्यर्थं मा करोतु महोदय, समयम् अतिमूल्यमस्ति अस्माकं कृते। चिन्त्यतामिति उक्तश्च यतः। किं वदति? उक्तं मया। किम् उक्तं? मूलमिति। भवान् मूलस्य उक्तवान् न? मूलम् अथ तन्मध्यतः सुमतिर्नाम सचिवः। सुमतिर्नाम सचिवः
प्राह अशाश्वतोऽयं जीवितव्यविषयः प्रभूतकालज्ञेयानि शब्दशास्त्राणि अत्र ये स्ट्रोक् न आवश्यकं सुमतिर्नाम एव सम्यक् सुमतिर्नाम पूर्वमासीत् तदर्थम् उक्तम् सचिवः प्राह अशाश्वतोऽयं जीवितव्यविषयः प्रभूतकालज्ञेयानि शब्दशास्त्राणि संक्षेपमात्रं शास्त्रं किञ्चिदेतेषां प्रबोधनार्थं चिन्त्यतामिति उक्तश्च यतः। अस्तु किञ्चित् पदविच्छेदनं कर्तुं शक्नोति वा भवान्? पदविच्छेदं कृत्वा पठितुं शक्नोति? पदविच्छेदं नीचे अतः अस्ति, परन्तु इति दृष्ट्वा श्लोकं दृष्ट्वा इति वाक्यं दृष्ट्वा पदविच्छेदनं कृत्वा पठितुं शक्नोति वा? प्रयासः कुर्वन् अस्मि इदानीं। अथ इति पश्यन्नेव। अथ तत् मध्यतः सुमतिः नाम सचिवः प्राह अशाश्वतः अयम् अस्तु जीवितव्यविषयः जीवितव्यविषयः प्रभूतकालज्ञेयानि समस्तपदं शब्दशास्त्राणि तत् संक्षेपमात्रं तत् प्लस् संक्षेप प्लस् मात्रं तत् संक्षेपमात्रं शास्त्रं किञ्चित् एतेषां प्रबोधनाय चिन्त्यताम् इति उक्तः च यतः। अस्तु, उत्तमं महोदय, उत्तमं पठितवान्, धन्यवादः। पदच्छेदः कः पठति? अग्रे विवेक अभवत् खलु, विवेक विद्या अभवत्। तदनन्तरं लक्ष्मी अभवत्। कः इदानीं पिप्पारी किमपि नाम अस्ति खलु, पिप्पारी, श्रीधर पिप्पारी। कः सः गतवान् वा? श्रीधर पिप्पारी सः गतवान् अर्थात्। सर मुरलीकृष्ण। उमारामन् पदच्छेदः पठतु। उमारामन्। हरि ओम्, पठितुं शक्नोति वा उमारामन् जी? अस्तु, लक्ष्मी जी पुनः उपरि गच्छामि। लक्ष्मी जी पठितुम् इच्छति? न। सुरेश बाबू, माधवी इदानीम् आगतवती। सुरेश बाबू पठितुम् इच्छति वा पदच्छेदम्? आमां महोदय। पठतु। अथ तन्मध्यतः सुमतिः नाम सचिवः प्राह। अर्थात् किम्? अस्ति उक्तवान्, अवदत् उक्तवान्। अस्तु, प्राह। अशाश्वतः अयं जीवितव्यविषयः प्रभूतकालज्ञेयानि
शब्दशास्त्राणि तत् संक्षेपमात्रं शास्त्रं किञ्चित् एतेषां प्रबोधनार्थं चिन्त्यताम् इति उक्तं च यतः उक्तं ताप्रक्षेपं नपुंसकरूपम् उक्तं च यतः इति वाक्यम् उक्तं यतः इति वाक्यं तेन उक्तम् एकः सचिवेन उक्तम् एतद् वाक्यम् उक्तं कर्मणिप्रयोगवाक्यम् एतत् वाक्यं केन सचिवेन उक्तम् अस्य अर्थं किमस्ति तात्पर्यं पठतु ततः तेषां मध्ये स्थितः सुमिता नामकः सचिवः अवदत् सम्यक् दृष्ट्वा पठतु महोदय सुमति नामकः सचिवः अवदत् प्राह इति अवदत् अर्थम् अवदत् प्राह अर्थात् अवदत् अर्थात् अवदत् उंडेनु अवदत् इदम् अस्माकं जीवितमेव सचिव उंडेनु अवदत् टोल्ड చెప్పెను वद धातु वदति भाषते इदं वाचते इदम् अस्माकं जीवितमेव जीवितम् एव अशाश्वतं शाश्वतं न एव अशाश्वतं शास्त्राणि तु दीर्घकालेन संपादनीयानि भवन्ति अतः अशाश्वते जीवने सर्वमपि शास्त्रम् अध्येतुं नैव शक्यम् वृद्धिसन्धि करेक्ट उत्तमम् अतः एतेषां प्रबोधनाय शास्त्रसंक्षेपमात्रं शास्त्रं संक्षेपमात्रं सूक्ष्मरूपेण शास्त्रं सूक्ष्मरूपेण पठितुम् आवश्यकम् इति शास्त्रसंक्षेपमात्रं किञ्चित् कथं बोधनीय कथं तथा कथं कथां नास्ति कथाम् अर्थात् कथम is ककारं सप्तककाराల్లో ककारं कथाम् अर्थात् इंको मीनिंग वस्तुंది कथाम् अन्यं भावं भवति किंचित कथं बोधयामि मिलित्वा बोधनीयमिति भवन्तः चिन्तयन्तु इति अर्थम् भवान् कथम् अवगाहनं कृतवान् वदतु स्वीयवाक्येन वक्तुं शक्नोति वा न शक्नोति वा ततः तेषां मध्ये स्थितः एकः सुमिता नामकः सचिवः इति उक्तवान् ततः तेषां मध्ये एकः सचिवः ततः तेषां मध्ये एकः सचिवः आसीत् स तस्य नाम सुमतिः सः उक्तवान्
सः अवदत् तथा त्रीणि सः वाक्यानि अवदत्। लिखितुं शक्नोति तथैव अत्र कति क्रियापदानि सन्ति स्थितः एकः अस्ति नामः द्वितीयमस्ति नामकः द्वितीयमस्ति तृतीय अवदत् त्रीणि ब्रेकअप कर्तुं शक्नुमः तेषां मध्ये एकः सचिवः अस्ति आसीत् आसीत् तस्य नाम सुमतिः अस्ति आसीत् तस्य नाम सुमतिः आसीत् सः सचिवः अवदत् उक्तवान् अवदत् नामकः नामकः क्रिया न क्रिया नास्ति परन्तु अत्र नामकः अस्ति अध्याहारः सुमति नामकः सचिवः अस्ति अस्ति अध्याहारं स्थितः अस्ति खलु स्थितः खलु स्थितः एव तत्रापि आगच्छति इदम् अस्माकं जीवितमेव अशाश्वतम् वाक्ये कानिचन क्रियापदानि सन्ति तानि स्वीकृत्य सुलभ सरलवाक्येन लिखितुम् आवश्यकं तथैव सम्यक् अवगाहना भविष्यति अस्तु सो अग्रे पठतु महोदय अग्रे वदतु महोदय इदम् अस्माकं जीवितमेव शाश्वतं नास्ति जीवितं शाश्वतं नास्ति अशाश्वतं नास्ति करेक्ट उत्तमम् अस्माकं जीवितं शाश्वतं नास्ति शास्त्राणि तु दीर्घकालेन सम्पादनीयानि अस्ति अस्माकं जीवनं 50 एव 60 एव 70 एव 80 एव 90 एव अथवा 100 इतोपि अधिकं न भविष्यति खलु आं महोदय तो इदम् अस्माकं जीवनम् एव अशाश्वतम् अस्ति स्वल्पसमयम् अस्ति अधिकसमयं नास्ति यदा भरद्वाज महर्षिः वेदानां पठितुम् आरम्भं कृतवान् 100 संवत्सराणि पठितवान् समाप्तं न अभवत् सः ब्रह्म तपस् कृत्वा पुनः 100 वत्सराणि स्वीकृतवान् पुनः वेदानां पठितवान् तदापि समाप्तं न अभवत् पुनः तपस् कृत्वा पुनः 100 संवत्सरं स्वीकृतवान् तदापि समाप्तं न अभवत् ततः सः ब्रह्माणां पुरतः उक्तवान् कति संवत्सराणि भविष्यति आवश्यकम् इति पठितुं तदा ब्रह्मा वदति भवतः मुष्टि रेणु अस्ति खलु अत्र पर्वतमस्ति सः तत्र पर्वतं दर्शितवान् परशुं दर्शितवान् पर्वतम् दर्शयित्वा उक्तवान् अत्र 3 पर्वतानि सन्ति खलु 3 वेदानि 3 पर्वतानि 3 वेदानि वेदाः सन्ति 3 वेदाः सन्ति अवगाहना करोतु भवान् मुष्टि पर्यन्तं सैकतं स्वीकरोतु सैकतम् अर्थात् सैंड इసుక मुष्टि पर्यन्तं सैकतं स्वीकरोतु तत् मात्रं भवान् पठितवान् इदानीं पर्यन्तं 300 वर्षाणि मुष्टि परिमितं वेदमेव पठितवान् भवान् सो नालेड्ज् अपरिमितम् अस्ति सर्वदा तस्य ज्ञातुं बहु समयं आवश्यकं परन्तु अस्माकं जीवनं बहु स्वल्पम् अस्ति शास्त्राणि
शास्त्राणि सम्पादनीयानि दीर्घकालं भवन्ति। जीवितकालं करोति चेदपि समाप्तं न भवति। जीवितकालम् आवश्यकं। मिनिमम् न्यूनं पठितुम् आवश्यकं चेदपि बहु समयम् आवश्यकं। न्यूनम् अति न्यूनं पठितुम् आवश्यकं चेदपि यदा जीवनार्थं किमपि आवश्यकं तत् पठितुमपि बहु संवत्सराणि आवश्यकं भविष्यति। शास्त्राणि तु पठतु। अतः अशाश्वतजीवने सर्वापि शास्त्राणि अध्ययनं न शक्यते। अस्तु। अतः किञ्चित् कथं शास्त्ररूपेण बोधनं करोति इति चिन्तयन्तु। करोति चेत् सम्यक् भवति इति चिन्तयन्तु। तथैव पाठयितुं चिन्तयतु। अर्थात् शास्त्रं संक्षेपरूपेण कोऽपि वक्तुं शक्नोति चेत् ज्यूस् रसं निष्कास्य रसं पिण्डान् ఏమంటారు पेषणं कृत्वा कोऽपि ददाति चेत् सम्यक् भवति इति। अस्तु। उमारामन् जी, माधवी आगतवती खलु? माधवी जी गतवती, गतवती सर माधवी। उमारामन् पठितवती? अहं पठामि। మహోదయ ఎవరో మురళీకృష్ణ అని చదువుతారని ఇందాక నుంచి చెప్తున్నారు పాప. ఉన్నారా? మురళీకృష్ణ తదనంతరం ఉమారామన్ పఠతు, తదనంతరం మురళీకృష్ణ పఠతు। మూలం అహం పఠామి। అనంతపారం కిల శబ్దశాస్త్రం స్వల్పం తథాయుర్భ అవశ్య విఘ్నః తథాయుర్భవశ్చ విఘ్నాః సారంతతో గ్రాహ్యమపాస్య ఫల్గు హంసేర్యథా గ్రాహ్యమపాస్య ఫల్గు హంసేర్యథా క్షీరమివాంబు మధ్యాత్ అనంతపారం కిల శబ్దశాస్త్రం స్వల్పం తదా బహవశ్చ విఘ్నాః సారంతతో గ్రాహ్యమపాస్య ఫాల్గు హంసైర్యథా క్షీరమివాంబు మధ్యాత్। अस्तु। पदच्छेदः का पठति? मुरलीकृष्ण महोदय। आं सर। पठतु, पदच्छेदः पठतु। अनन्तपारं किल शब्दशास्त्रं स्वल्पं तथा आयुः बहवः विघ्नाः सारं ततः ग्राह्यम् अपास्य फल्गु हंसैः यथा क्षीरम् इव अम्बुमध्यात्। अन्वयः पठतु। अन्वयार्थात् किमस्ति? अन्वयार्थात् किमस्ति? अन्वयार्थं श्लोकं वाक्यरूपेण लिखितं चेत् अन्वयः। No, I could not express in Sanskrit. अत्र विवरणं न भविष्यति। अन्य पदानि अपि न भविष्यति। यदा श्लोके पदानि सन्ति तानि पदानि एव सन्ति, परन्तु वाक्यरूपेण लिखितं। तथैव वाक्यरूपश्लोकम् अस्ति। श्लोकं वाक्यरूपेण इति अन्वयः, अन्वयक्रमः, अन्वयः। शब्दशास्त्रम् अनन्तपारं किल तथा आयुः स्वल्पं च विघ्नाः बहवः ततः फल्गु अपास्य सारं ग्राह्यं यथा हंसैः अम्बुमध्यात् क्षीरम् इव।
इदानीं कः न पठितवन्तः इदानीं पर्यन्तं, कः का न पठितवन्तः इदानीं पर्यन्तम्? अग्रे आगच्छतु। तात्पर्यं सर पठितुम् इच्छति वा? अग्रे आगच्छतु। व्याकरणादिशास्त्रस्य पारः एव नास्ति। अस्माकम् आयुः तु अल्पमेव। तन्मध्येपि बहवः विघ्नाः भवन्ति। अतः सर्वस्य अध्ययनं नैव च शक्यम्। सर्वस्य अध्ययनं नैव शक्यम्। तस्मात् शास्त्रेषु अपि निस्सारं यदस्ति तत्सर्वं परित्यज्य सारभूतं यदस्ति तदेव गृहीतव्यम्। हंसाः तेभ्यः जलमिश्रितं क्षीरं दत्तं चेत् अपि तन्मध्यतः जलं परित्यज्य क्षीरमेव यथा गृह्यन्ति तथा अस्माभिः अपि निस्सारं परित्यज्य सारमात्रं ग्रहीतव्यम्। अर्थात् किमस्ति? व्याकरणादिशास्त्र पारम् एव नास्ति। पारमर्थात् किम्? తీరం ఒడ్డు पारमर्थात् तीरं। पारमर्थात् तीरं तीरं नास्ति। व्याकरणम् इति नदी चिन्तयामः, तस्य पारं नास्ति। पारं नास्ति। समुद्रमस्ति। अनन्तं भवेत्। समुद्रस्य पारमस्ति वा? नास्ति। नास्ति। तदेव नदी पारं भविष्यति, समुद्रं पारं न भविष्यति। न पारं। व्याकरणं नदी पश्यामः, परन्तु पारं नास्ति। तीरं नास्ति तस्य इति। यदा कथं शृणुयामः? विशालमस्ति, बहु विशालमस्ति। शास्त्रेषु अपि निस्सारं भवति। क्षीरमेव गृह्यन्ति निस्सारं परित्यज्य। सारमात्रं ग्रहीतव्यम्। अस्तु, सारमात्रं ग्रहीतुम् आवश्यकम्। आवश्यकम्। हंसा जलमिश्रितं क्षीरं दत्तं चेदपि जलं परित्याग करोति। क्षीरमेव जलं त्यक्त्वा क्षीरमेव पिबति। क्षीरमेव पिबति। जलं त्यक्त्वा क्षीरमेव पिबति। तथा अस्माभिः अपि निस्सारं परित्याग कुर्यात्। परित्यज्य सारमेव ग्रहीतव्यम्। अहमपि निस्सारं त्यागं कुर्यात्। निस्सारं त्यागं कुर्यात्। सारमात्रमेव स्वीकर्तुम् ग्रहणं ग्रहीतुम् आवश्यकं। सारमेव ग्रहीतुम् आवश्यकम्। ग्रहीतव्यम् आवश्यकम्। व्याकरण आदि शास्त्रस्य व्याकरण आदिशास्त्रस्य अर्थात् व्याकरणम् एकमेव नास्ति। व्याकरणं तदैव तदनन्तर मनुस्मृति तदैव उक्तवान् खलु। अर्थशास्त्रं, वात्सायनशास्त्रं, कामशास्त्रं तदैव उक्तवान् खलु। व्याकरण आदिशास्त्रस्य पारम् एव न अस्ति। पारम् एव न अस्ति। अस्माकम् आयुः, अस्माकं वयः अति स्वल्पम्, अल्पमेव अति स्वल्पम् एव। शारदा मातः भवती स्वीयवाक्येन वदतु इति। व्याकरणानि विशालः सन्ति, तत्र पारं नास्ति। अस्माकं जीवितं स्वल्पम् अस्ति। जीवने बहवः विघ्नाः सन्ति। यदा हंसः क्षीरमिश्रितं जलमिश्रितं क्षीरं दत्तं, हंसः क्षीरमेव पिबति।
जलं त्यजति ततः एव शास्त्रसार पठित्वा स्वीकृत्वा अति उत्तमं शास्त्रं निस्सारं त्यजनीयम् निस्सारं त्यक्त्वा शास्त्रं सारं सारमेव ग्रहीतुम् आवश्यकं पठनीयं सारमेव पठनम् आवश्यकं तथैव त्वरितं गन्तुं शक्नुमः त्वरितं पठितुं शक्नुमः आयुर्भवश्च रेफसन्धिः गुरुजी आयुर्भवश्च रेफसन्धि आयुर्भवश्च रेफसन्धि विसर्गरेफसन्धि तो व्याकरण आदि शास्त्रस्य पारम् एव नास्ति अस्माकं वयं शब्दस्य अस्माकं षष्ठी विभक्ति अस्माकं आयुः अल्पम् एव तत् मध्ये अपि तन्मध्ये अपि बहवः बहु शब्दस्य बहुवचनं बहवः विघ्नाः बहवः विघ्नाः भवन्ति स्वस्य अर्थात् अस्माकस्य अध्ययनं न एव शक्यं स्वस्य अर्थात् तस्य अध्ययनं एव स्वस्य अध्ययनं एव न एव शक्यं सर्वस्य अध्ययनं तस्मात् शास्त्रेषु अपि निस्सारं यत् अस्ति यदस्ति यत् प्लस अस्ति यदस्ति यदस्ति तत्सर्वं तत् प्लस सर्वं तत्सर्वं परित्यज्य सारभूतं यत् अस्ति यदस्ति तदेव तत् प्लस एव तदेव तत् प्लस एव तदेव जस्तु सन्ति तदेव ग्रहीतव्यम् कदा यदा कथं ग्रहीतव्यं शास्त्रेषु यदा निस्सारम् अस्ति शास्त्रेषु किं वदतु शास्त्रेषु यदा निस्सारम् अस्ति तेव परित्यज्यं तदैव जलं परित्यज्य तदैव नास्ति तदैव वक्तुं न शक्यते यदा मिश्रितम् अस्ति जलमिश्रित क्षीरम् अस्ति तत्र जलरूपेण निस्सारम् अस्ति खलु यदा अत्र वाक्यं यथा रचितुम् आवश्यकं यदा हंसः जलमिश्रितं जलमिश्रितं क्षीरे जलं त्यक्त्वा क्षीरम् एव पिबति क्षीरम् एव ग्रहणं करोति गृह्यति तथा अस्माभिः अर्थात् तृतीया विभक्ति वयं शब्दस्य शास्त्रेषु निस्सारशास्त्राणि परित्यज्य शास्त्रे सारभूतं परित्यज्य शास्त्रे निस्सारभूतविषयानि परित्यज्य सारभूतविषयानि एव स्वीकृतं ग्रहीतव्यं सारभूतविषयानि एव अध्ययनं ग्रहीतव्यम् आवश्यकम् इति उक्तवान् एषः सुमतिर्नाम सचिवः सुमतिर्नाम सचिवः तथैव उक्तवान् सूचितवान् खलु किम् उक्तवान् शारदामाता पठतु मूलं न्यासालङ्कारः महोदय पठतु तदा तदात्रास्ति विष्णुशर्मा नाम ब्राह्मणः सकलशास्त्र पारङ्गमः छात्र संसदि लब्धकीर्ति तस्मै समर्पयतु एतान् नूनं द्राक् प्रबुद्धान् करिष्यति इति तत्
इति तत् अत्र अस्ति विष्णुशर्मा नाम ब्राह्मणः सकलशास्त्र पारंगमः करेक्ट है सर అది వర్డ్ पारंगमः करेक्ट ओके पारंगमः शास्त्र संसदि लब्धकीर्तिः तस्मै समर्पयितुम् एतान् नून द्राक् प्रबुद्धान् करिष्यति इति अतः एवं क्रियताम् अत्र विष्णुशर्मा नाम विप्रः अस्ति अयं छात्राणां समुखे अस्य महती कीर्तिः अस्ति भवान् एतस्मै स्वपुत्रान् अर्पयतु एषः निश्चयेन तान् शीघ्रमेव प्राज्ञान् करिष्यति इति कोऽपि अग्रे आगच्छति वा इति वक्तुम् अर्थं वक्तुं कोऽपि हरि ओम् महोदय वदतु तात्पर्यं पठामि वा तात्पर्यं का वक्तुम् इच्छति वर्धनम् वदतु पदच्छेदः कदा खलु महोदय पठतु तत् अत्र अस्ति तदस्त्रास्ति अत्र त्रयः पदानि सन्ति तत् अत्र अस्ति विष्णुशर्मा नाम ब्राह्मणः सकलशास्त्रपारङ्गमः छात्रसंसदि लब्धकीर्तिः तस्मै समर्पयतु एतान् नूनं द्राक् प्रबुद्धान् करिष्यति इति इति न इति उंडनु కూడా इति అది इति अत्र अस्ति इति आवश्यकम् अत्र इति आवश्यकम् टाइपिंग मिस्टेक महोदय ये विष्णु शर्मा नाम विशेषणम् अस्ति खलु सकल शास्त्र पारंगमः छात्र संसदि लब्धकीर्तिः विष्णु शर्मा नाम विशेषणम् अस्ति खलु विशेषणं किं विशेषणम् अस्ति तत्र सकल शास्त्र सकल शास्त्र पारंगमः विष्णु शर्मा छात्र संसदि विष्णु शर्मा लब्धकीर्तिः विष्णु शर्मा छात्र संसदि लब्धकीर्तिः विष्णु शर्मा छात्र संसदि अर्थात शास्त्र मध्ये शास्त्र समूह मध्ये संसदि अर्थात समूहं छात्र समूहे लब्धकीर्तिः छात्रेषु समूहे प्राप्तवान् यः शास्त्र समूहे उत्तम कीर्तिः प्राप्तवान् सः विष्णु शर्मा यः सकल शास्त्र पारंगमः सः विष्णु शर्मा अस्ति क्रियापदम् ब्राह्मणः सः विष्णु शर्मा सर लास्ट सेंटेंस सकल शास्त्र पारंगमः शास्त्र संस्कृति लब्धकीर्तिः विष्णु शर्मा इति विशेषणानि सन्ति सर लास्ट सेंटेंस नूनं द्राकं प्रबुद्धान् करिष्यति इति व्हाट इज द मीनिंग सर नूनम् अर्थात् निश्चयेन ओके नूनम् अर्थात् निश्चयेन द्राक् मीन्स् त्वरितगतेन ओके द्वाक् अर्थात् त्वरितगतेन निश्चयेन त्वरितगतेन प्रबुद्धान् अर्थात् बुद्धिमन्तः करिष्यति प्रबुद्धान् बहुवचनं प्रबुद्धान्
प्रबुद्धं करिष्यति एकवचनं, बुद्धिमान् करिष्यति, प्रबुद्धान् करिष्यति, बुद्धिमन्तः करिष्यति. That means Vishnu Sharma शीघ्रमेव तव पुत्रान् बुद्धिमन्तः करिष्यति. कर्तुं तस्मै शक्नोति. समर्पयेत् एतान्. ఇక్కడ ఏంది గురుగారు तस्मै అర్థం కాలేదు. समर्पयति एतान्. तस्मै Send them to him. तेषां समीपं प्रेषयतु. भवान् पुत्रान् इति सप्तमी विभक्ति न संसद् संसदि संसदि सप्तमी समीपे समूहे छात्रेषु समूहे సమూహమునందు छात्रेषु समूहे लब्धकीर्ति अस्तात् कीर्ति प्राप्तवन्तः प्राप्तवान् लब्धकीर्तिः मीन्स् कीर्ति प्राप्तवान् लब्धं लब्धमत शेषं कीर्ति शेषम् अभवत् तस्य अर्थात् कीर्ति प्राप्तवान् లభతే లభ్యతే लभते लभ्यते लभते मीन्स् प्राप्तवान् कीर्तिमान् कीर्तिमान् अर्थात् कीर्तिमान् अस्ति अत्यन्त कीर्तिमान् अस्ति सो इट् मीन्स् एक्स्पीरियन्स्ड् अनुभवज्ञः बहु अनुभवज्ञः इति सूचयति बहु अनुभवज्ञः शास्त्रपण्डितः बहु अनुभवज्ञः ब्राह्मणः तां समर्पयतु तं समर्पयतु भवान् पुत्रान् इति सूचितवान् सः सुमतिर्नाम सचिवः अस्तु अग्रे गच्छामः तदनन्तरं सा राजा तदा स्थापयामः अग्रे गच्छामः सा రాజా తదా ఎవరు మీరేనా మళ్ళా మీరు ఎవరైనా అవకాశం ఉందా చూద్దాం కోపి అన్యः కోపి పఠితుम् इच्छति वा Shall I read, sir? पद्मावती जी पठतु सा राजा तदा कश्य तदा कन्या तदा कातरन्तरं रकारं तदा कन्या विष्णु शर्मा प्रभो शर्माहूय विष्णु शर्मा आहूय विष्णु शर्माहूय प्रोवाच प्रोवाच भो भगवन् मदनुग्रहार्थ मद अनुग्रहार्थम् एतान् अर्थशास्त्रं प्रति सदृशान् विदधासि तथा कुरु तादृशं तथा कुरु तदाहं त्वां शासनसतेन योजयिष्यामि पदच्छेदः राजा तत् आकर्ण्य विष्णु शर्माहूय प्रोवाच भो भगवन् मदनुग्रहार्थम् एतान् अर्थशास्त्रं प्रति द्वाक् यथा economics मम इच्छार्थं मम अभ्यर्थनार्थं
मम वर्धनेन ओके मदनुग्रहार्थम् अहं मदनुग्रहार्थं अहम् आग्रहामि, अहं पृच्छामि, अहम् अभ्यर्थना करोमि इति। I thought is near. एतान् प्रति वाक् यथा अनन्य सदृशान् विदधासि तथा कुरु। विदधासि अर्थात् विदधासि मीन्स् ज्ञानं, दासि प्राप्तं, विदधासि ज्ञानप्राप्तं तथा कुरु, विदधासि तदा अहं त्वां शासनशतेन योजयिष्यामि। शासनशतेन योजयिष्यामि। तात्पर्यं वदतु। राजा अमरशक्तिः तत् श्रुत्वा झटति एव विष्णुशर्माणाम् आहूय तम् अवदत्, भो पूज्य, मम एते पुत्राः शीघ्रमेव विशेषतया अर्थशास्त्रे अत्यन्तं कुशलाः यथा भवेयुः तथा करोतु। यदि भवान् तत् करिष्यति तर्हि अहं ग्रामसतस्य अधिकारदानेन भवन्तम् आत्ममानयामि इति। सम्मानयामि इति। सम्मानयामि। अहं दोषं लिखितवान्, क्षम्यताम्। सम्मानयामि लिखितम् आवश्यकं तत्र। पुनः लिखित्वा प्रेषयामि। सम्मानयामि इति। अस्तु। कुत्र अस्ति अस्माकं? अस्ति सम्मानयामि, योजयिष्यामि इति उक्तवान्। योजयिष्यामि अत्र अत्र स्थापयामः। किमपि सन्देहः सन्ति चेत् पृच्छतु इति अवगतमस्ति खलु इति। शारदामाता इति किञ्चित् विवरणं ददातु। महोदय, अहं वदामि। अमरशक्ति राजा विष्णुशर्मान् आहूतवान्। अवदत्, हे विष्णुशर्मा, पूज्यः, मम एते त्रीन् पुत्रान् पूज्य मम शीघ्रमेव अर्थशास्त्रे कुशलाः करोतु। यदि अतः करोतु तम् अहं 100 ग्रामं दानं करिष्यामि। ग्रामं दानं करिष्यामि, दानं ददामि, दानं करिष्यामि। राजा अमरशक्तिः तत् श्रुत्वा झटति। झटति अर्थात् किम्? इम्मिडियेट्। त्वरितगतेन। झटति अर्थात् त्वरितगतेन, विना किमपि कालव्यर्थं न कृत्वा विलम्बेन। झटति प्रकाशयति खलु। रत्नं झटति प्रकाशयति। यदा सूर्यकिरणे दिशति तदा झटति इन्द्रमणि प्रकाशयति। सूर्यकान्ति त्वरित समय अधिकसमयं न स्वीकृतवान्। तत्समये एव उक्तवान्। कः उक्तवान्? राजा। किम् उक्तवान्? किं कृतवान्? विष्णुशर्मान् आहूतवान्। कमान्, विष्णुशर्मा आह्वयतु इति उक्तवान्। किमपि समयं व्यर्थं न कृतवान्। कः? राजा। शर्मणम् आहूय आह्वानं कृत्वा इति अवदत्। किम् अवदत्? हे पूज्य विष्णुशर्मा महोदय, मम एते पुत्रान् पश्यन्तु।
ते शीघ्रमेव तेषां शास्त्रज्ञानं नास्ति। अहं भवतः भवतः सारूप्य पंडिताम् एव अन्वेषणं करोमि। भवान् मां मिलितं मम अत्यन्त सौभाग्यमस्ति। भवान् आगतवान्। कृपया मम पुत्रान् सम्यक् आधीयतु, सम्यक् अध्ययनं कारयतु। शास्त्रेण अध्ययनं स्वाध्ययनम् अर्थात् स्वस्य अध्ययनं, स्वस्य स्वाध्ययनं किमपि नास्ति, अध्ययनं कारयतु। వాళ్ళ చేత అధ్యయనం చేస్తే తైః అధ్యయనం कारयतु। शीघ्रमेव विशेषतया अर्थशास्त्रे सः अर्थशास्त्रे विषये उक्तवान्। अर्थशास्त्रे अर्थात् economics, राजनीतिक एकोनॉमिक्स तथैव सर्वं अर्थशास्त्रम् इस् economics. एडमिनिस्ट्रेशन् विषये किमपि व्यावहारिकसम्बन्धितविषये अर्थशास्त्रं भविष्यति। यदा अर्थं प्राप्तुम् आवश्यकं तथा के विषयानि ज्ञातुम् आवश्यकं तानि विषयानि सर्वे अर्थशास्त्रे भविष्यति। एडमिनिस्ट्रेशन् वा या राज्य एडमिनिस्ट्रेशन् वा या राज्य तथैव अन्य विषयानि वा किमपि सर्वाणि अर्थशास्त्रम् अर्थात् मेनली एडमिनिस्ट्रेशन ऑफ द किंगडम। अत्यन्तां राज्य परिपालना यंत्र तंत्रं, राज्य परिपालना यंत्र तंत्रम् इस् अर्थशास्त्रम्। सो सर्वाणि विषयानि भविष्यन्ति तत्र। अर्थशास्त्रे अत्यन्तं कुशलाः अर्थात् अति उत्तमरूपेण, सूक्ष्मरूपेण, चतुररूपेण यथा आवश्यकं, यथा भवेयुः, यथा आवश्यकं तथा करोतु। यथा भवेयुः अर्थात् कुशलरूपेण कथं करणेन कुशलः भविष्यति तथा करोतु। तथा करोतु। यदि भवान् तत् करिष्यति तर्हि अर्थात् भवान् तत् करिष्यति चेत् यत्तत् प्रयोगे चेत् परिवर्तनं कर्तुं शक्नुमः। यदि तर्हि प्रयोगतः चेत् परिवर्तनं कर्तुं शक्नुमः। कथं करणीयः? यदि त्यक्त्वा तर्हि स्थले चेत् स्थापयतु। भवान् तत् करिष्यति चेत् अहं ग्रामशतस्य अधिकारदानेन अर्थात् शतस्य ग्रामाधिकारी करोमि, शतग्राम अधिकारी करोमि। ग्रामशतः अर्थात् ग्रामस्य के धनं प्राप्तं तान् शुल्कं प्राप्नोति, तं स्वीकर्तुं शक्नोति। शतस्य ग्रामस्य अधिकारम् अहं करोमि। भवन्तं सम्मानयामि, सम्मानं करोमि। त्यक्त्वा मा कर्तुम् आवश्यकम्। अहं कृतवान्, पुनः कथम् आगतं, तत्र कृतवान्। अहं परिवर्तनं कृतवान्। यः पुनः आयेव कथम् आगतं अत्र अहं लिखितवान्। त्यक्त्वा सा लिखितवान् यः अत्र शासनसूत्रं योजयिष्यामि अर्थात् सम्यक् సేవ్ నా कृतवान् स्यात्। తర్వాత చేస్తా ఉన్నారు గురుగారు, తర్వాత చేస్తా అన్నారు మీరు అది యాక్చువల్లీ యः वस्तुतः यः अहं कृतवान् त्यक्त्वा सा लिखितवान्, परन्तु सेव् न कृतवान् स्यात्। तथैव पुनः आगतम् अत्र सम्मानयामि इति। सम्मानयामि सा त्यक्त्वा सा पश्यतु, सम्मानयामि इति उक्तवान्। अत्र स्थापयामः। सम्मानं करोमि, सम्मानयामि। आगामी आगामी सप्ताहे
शिष्टं पठामः। शिष्टं 2 श्लोकाः सन्ति, 2 or 3 श्लोकाः सन्ति, ते शिष्टं पठामः। अस्तु, धन्यवादः महोदय। प्रार्थना कुर्मः। प्रार्थना कोऽपि वक्तुम् इच्छन्ति वा? शारदा भगिनी, आं महोदय। प्रार्थना कुर्मः। स्वस्ति प्रजाभ्यं परिपालयन्तां न्यायेन मार्गेण महीं महिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु। काले वर्षतु पर्जन्यः पृथ्वी सस्यशालिनी देशोऽयं क्षोभरहितो ब्राह्मणाः सन्तु निर्भयाः अपुत्राः पुत्रिणः सन्तु अपुत्राः पुत्रिणः सन्तु पुत्रिणः सन्तु पौत्रिणः अधनाः सधनाः सन्तु जीवन्तु शरदां शतं। सत्यं वद धर्मं चर स्वाध्यायान् मा प्रवदः। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांतिः। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांतिः। स्वस्ति। भगिनी धन्यवादः। राष्ट्रगीत आलापनम्। 1 minute, I'll get up. जनगण मन अधिनायक जय हे भारत भाग्य विधाता। पंजाब सिंधु गुजरात मराठा द्राविड उत्कल वंगा विंध्य हिमाचल यमुना गंगा उज्ज्वल जलधि तरंगा। तव शुभ नामे जागे तव शुभ आशीष माहे गाहे तव जय गाधा। जनगण मंगलदायक जय हे भारत भाग्य विधाता। जय हे जय हे जय हे जय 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 हे। जय हिंद जय हिंद जय श्री राम जय श्री राम जय श्री राम जय श्री राम जय श्री राम। धन्यवादः सर्वेभ्यः सम्यक् धन्यवादः। अभवत्। सर्वेभ्यः पठन्ति। जयतु भारतं जयतु संस्कृतं। जयतु भारतं जयतु संस्कृतं। I'll end the session, Mahodaya. स्थापयामः। धन्यवादः महोदय। नमो नमः। धन्यवादः।